श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। आन्ध्रप्रदेशे अत्यन्तं पवित्रायाः कृष्णवेणीनद्यास्तटे मादिपाडु नामके ग्रामे श्री शारदा परमेश्वरी श्री महागणपत्यादि देवता सन्निधौ बहुभ्यः वर्षेभ्यः प्राक् अस्माकं सनातन वैदिकधर्मस्य मूलभूतानाम् आधारभूतानां वेदानां शास्त्राणां च प्रचारार्थं वेदवेदान्त गुरुकुल महाविद्यालयः कश्चित् समारब्धः आसीत्। अधुना जगद्गुरु श्रीमद् शंकर भगवत्पूज्य पादाचार्यैः प्रतिष्ठापितेन अनेन दक्षिणाम्नाय शृंगेरी शारदा पीठेन प्रवर्त्यमाने निरुह्यमाने